नारद उवाच प्रणम्य शिरषा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुष्कामार्थसिद्धये प्रथमं वक्रतुण्डंश्च एकदन्तं द्वितीयकं तृतीयं कृष्णबिङ्गाक्षं गजवक्त्रं वक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विगडमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननम् द्वादशैदानि नामानि त्रिसन्ध्यं हपडे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थिलभदे विद्याम् धनार्ति लभदे धनं पुत्रार्तिलभदे पुत्रान् मोक्षार्ति गतिम् गतिं जपेद्गणपतिस्तोत्रं षड् बिर्मासैः फलम् प्लभेत् संवत्सरेण सिद्धिं च लभदे नात्र संशयः अष्टभ्यो ब्राह्मणेऽप्यक्ष लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसाददः इति श्रीनारदपुराणे सङ्कष्टनाशनं नाम गणेशस्तोत्रं सम्पूर्णम्